ओम प्रथमचरितस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दा शक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वमृगवेदः स्वरूपम् श्री महाकाली प्रीत्यर्थे प्रथम चरितजपे विनियोगः ध्यानम् ओम खड्गं चक्रगदेषु चापपरिघान् शूलं भुसुण्डीं शिरा शङ्खं सन्दधतीं करैः श्रीनयनां सर्वाङ्गभूषावृतां नीलास्वाद्युतिमास्य पाददशकां शिवे महाकालिकाम् यामास्तोऽप्सपिते हरो कमलजो हन्तो मधुं कैटभम् ॐ नमः षण्डिकायै ॐ ऐं मार्कण्डेयोवाच ॐ श्रावर्णे सूर्यतनयो यो मनो कथतेष्टमः निशामय तदुर्वतीं विसराततो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागा श्रावर्णे स्तनयो रवे स्वारोदशे हरे पूर्वं चैत्रवंशो समभव सुरथो नाम राजाभूत् समस्ते चितमण्डले तस्य भार्यता सम्यक् प्रजापुत्राण्यभोरशान् बभूवु शत्रुवो भूपा कोलाविध्वंसिनस्तदा तस्य भवत् युद्ध मतिपरवलदण्डिना न्यूनैरविषययुद्धे कोलाविध्वंसि विरजता ततः स्वपरमायातो निजदेशाधिपो भवत् आक्रान्तः महाभागः तैस्तदा प्रबलार्भिः अमात्यैर्बलिर्दृष्टैर् दुर्गतस्य दुरात्मभिः कोशो बलं चापहृतं तत्रापि स्वपरे तथा ततो मृगया व्याजेन हृतस्वाम्याश्च भूपति एकाकी हयमारोह्य जगामागहनावना स तत्राश्रमाद्राक्षीत् द्विजीवनस्य मेधसा प्रशान्तस्वावदा किरणं पुण्यशिष्योपशोभिता तस्थौ कञ्च सकालं च मुनिना तेन सत्कृता इतस्यैतस्य वितरन् तस्मिन् मुनिवराश्रमे सोचिन्तयत तत्र महत्त्वाग्रश्चेतना मत्पूर्वे पालितं पूर्वं मया हीनं पुरोहितः मद्भृते रसभृते धर्मता पालते नवान् न जाने सा प्रधानो मे सूरहस्ते सदा मदः महो वैरव संयातः कानभोगानुलभसते ये ममानुगता नित्यं प्रसादधनभोजने अनुवृत्तिं ध्रुवमतेर्य कुर्वन्त्यन्नमहीवृताम् असम्यग्व्यशीलस्य कुर्वद्भिः सततं व्ययं सञ्चिदासोऽधिवृक्षेण क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामाश पार्थिवान् तत्र विदुराश्रमाभ्यासे वैषमेकं ददर्श सा पृष्ठस्तेन कस्तो भो हेतुस्सागमनेत्रगा सशोकाविकस्मा त्वं दुर्मना इव रक्षसे इत्याकर्णवचस्तस्य भूपते प्रणयोदितं प्रत्युवाच सतं वैश्य प्रश्रयावनतो नृपं वैश्योवाच समाधिर्नां वैश्योः उत्पन्नो धनिनां कुले पुत्रदारे निरस्तस्य धनलोभाद साधुभिः विहीनस्य धनैर्दारै पुत्रैरादाय मे धनं वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलात्मिकां परवृत्तिं स्वजनानां च दाराणां चात्र संस्थिता किन्नु तेषां गृहे क्षेम मक्षेमं किनु साम्प्रतं कथं ते किनु सद्वृत्ता दुर्वृत्ताः न मे सुता राजोवाच ये निरस्तो भवालुब्धे पुत्रदाराभिर्धने ते शून्यवदा स्नेह मनोमस्तादि मानुष वैश्योवाच एवमेतद्धा प्राह भवानस्मद्गतं वचः किं करोमि न पधनाति मम निष्ठुरतां मनः ये सन्त्यज्य विदृष्टेऽहं तद्रूपे निराकृता पतिसुतरहार्दनं च हार्दिके सेव्य मे मनः किमेतं नाभिजानामि जाननापि महामते यत्रे मम पर्वणं चित्तं दिग्गणेषु विपन्नसु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते करोमि किं येन मनस्ते ते स्वप्रीतिषु निष्ठुरं मार्कण्डेयोवाच ततस्तो सहितो विप्र तमुनिं समुपस्थितौ समाधिर्ना वैश्योषो सचरार्धिव सत्तमा कृत्वा तुयो यथा न्यायं यथारं तेन संविदम् उपविष्टो कदा काश्चित् चक्रुतुर्वैश्य पार्थिवो राजोवाच
भगवन् स्वामहं भ्रष्टो मिच्छामेकं वदस्वत दुःखाय मे मनसा स्वचिताय तथा विना ममत्वं गतराज्यस्य राजज्ञेष्वपि जानतोऽपि यस्य निवेदं मुनिषत्तमा अयं चानिकृता पुत्रैर्दारे वृत्ते सतोजितः स्वधरेण च सत्यक्षस्ते सुहार्दे तदाप्यते एवमेषाहं च दाप्यत्यन्तो दुःखितो दृष्टदोषे विषये मम त्वाकृष्णमानसौ तत्किमेतन्महाभाग यन्मोहो ज्ञानिनो रवि ममास्य भवत्ये सा विवेकानन्दस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषये गोचरे विषयश्च महाभाग याति चैव पृथक् पृथक् दिवान्धा प्राणा केचित् रातावन्तः सदावरे केचिदेवा तथा रात्रो प्राणिनस्तुल्य दृष्टया ज्ञानिनो मनुजा सत्यं किं तु तेन हि केवलं यतो हि ज्ञानिना सर्वे पशुपक्षी मृगादयः ज्ञानं च मनुष्याणां यतेषां पक्षिणां मनुष्याणां च यतेषां तुल्यं तथोभयो ज्ञानेन सति पश्येतान् तरङ्गाक्षावचन्द्रुषु कर्णमोक्षादितान् मोहात् पीड्यमानान् वीक्षुतान् मानुषा व्याघ्र साविलासा सुतान् प्रति लोभात् प्रतिप्रकाराय नन्वेतान् किं न पश्यसि तथापि मम भावते मोहमदते निपातिता महामाया प्रभावेण संसारस्थितिकारणा तन्नाथविस्मयाकार्यो योगनिद्रा जगत्पते महामाया हरे शेषा तया सम्मोह्यते जगत् ज्ञानेन चेतांसि देवी भगवती सा बलादाकृष्णमोहाय महामाया प्रयच्छते तया विसृजते विश्वं जगदेता चराचरं सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तिर्हेतुभूता सनातने संसारबन्धहेतुश्च शैवसर्वेश्वरे द्रवी राजोवाच भगवान् काहि सा देवी महामायेति यां भवान् बलवीति तदुत्पन्ना सा कर्मास्यास किं द्विजा यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवान् तत्सर्वं श्रोतुमिच्छामि ततो ब्रह्मविदाम्बरान् ऋषिरुवाच नित्येव साधिकमूर्तिस्तया सर्वमिदं तथापि तत्समुपत्तिर्बहुधा सूर्यता मम देवानां कार्यसिद्ध्यर्थः महावीरभवति सा यदा उत्पन्नेतालोके सा नित्यापि विहीयते योगनिद्रा यदा विष्णो जगते कारणविकृते आसीनस्य समोजत कल्पान्ते भगवान् प्रभो तदा दावशो घोरो विख्यातो मधुकैटभो विष्णुकरणमलोद्भूतो हन्तो ब्रह्माण्डमुदयो शताभि कमले विष्णो स्थितोर्मा प्रजापते दृष्ट्वा तावसुरो चोग्रो प्रसूतं च जनार्दनान् तुष्टावयोगनिद्रां मेकाग्रहृदयस्थिता विमोधनार्थाय हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारणे निद्रां भगवते विष्णो रथुरां तेजसा प्रभो ब्रह्मोवाच त्वं स्वाहा त्वं सदा त्वं हि वसर्गाराश्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका सदा अर्धमात्रा सदा नित्या यानुचार्यादिशेषदा त्वमेव सन्ध्या सावित्रे त्वं देवी जननी परा त्वमेतद्धारिते विश्वं त्वमेतत्सृजते जगत् त्वमेतत्पालयते देवी त्वमस्यन्ते च सर्वदा विशिष्टोऽसि चिरूपा त्वं स्थितिरूपा च पालने तथा सकलरूपान्ते जगदोष्या जगन्मये महाविद्या महामाया महामेधा महास्मृते महामोहा च भवते महादेवी महासुरे प्रकृते त्वं च सर्वस्य गुणत्रय विभावने कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिदा तुष्टे त्वं शान्ति शान्तिरेव च खड्गने सूर्यने घोरा गदने च कर्णे तथा शङ्खने चापने बाण भुषुण्डे परिगायुधा सौम्या सौम्यतरा शेषा सौम्याभ्यस्त्वति सुन्दरे परापराणां परमा त्वमेवा परमेश्वरी यच्च किञ्चित्क्वचिद्वस्तु शतसत्त्वाखिलात्मिके तस्य सर्वस्य आसक्ते सा त्वं किमिस्तूयसे तदा या त्वया जगत्स्रष्टा जगत्पात्यति यो जगत् सोऽपि निद्रावसान्विता
हस्तामिस्तोतमहेश्वरा विष्णुः शरीरग्रहण महमीशान एव च कालिदासे तोदस्त्वान् कः स्तोत्रं सख्यवान् भवेत् शात्वमिदं प्रभावै स्वे रुदारे देवी संस्तुता मोहयितोदरादर्श वसुरो मधुकैटभो प्रबोधकचारिकस्वामी नियतामचितो लघो बोधश्चाकिलतामस्य हन्तुमेतो महाशुरो ऋषिरुवाच एवं सदा देवी तामसी तत्र वेदसा विष्णोर्बोधनार्थाय निहन्तो मधुकैटभो नेत्रस्य नासिका बाहुर्हृदयस्ततोरशान् निर्गम्य दर्शनेतस्तो ब्रह्मणोऽन्यजन्मनः उदस्तो चारगन्नाथः तया मुक्तो जनार्दनः एकार्णवेहिसयात् ततः स ददृशे ततो मधुकैटभो दुरात्मानः वतिवीर्या पराक्रमो क्रोधरक्तलक्षणे वक्तुं ब्राह्मणं जानितो धमो समुत्थाय ततस्ताभ्यां युविदे भगवान् हरे पञ्चवर्षसहस्राणि बाहुप्रहरणो विभो तावत्यबलोन्मत्तो महामाया विमोहितो उक्तवन्तो परोक्षस्थो प्रियतामिति केशवान् श्रीभगवानुवाच भवेतामदिमे दृष्टो मम वध्यावुवावपि किमन्येन वरेणाथ एतावद्यवरुणं मम ऋषिरुवाच वञ्चिताभ्यामिदधा सर्वपापोमयं जगत् विदोग्याभ्यामिदतो भगवानवनेक्षणः आवां जगने यत्रोर्मे शरीरेण परिनिकृता ऋषिरुवाच तथेत्युक्ता भगवता शङ्खचक्रादावृता कृत्वा चक्रेण वैच्छिन्ने जगने सरसीतयो एवमेषामपन्ना ब्रह्मणा संस्कृता स्वयं यभावस्य देव्यास्तु भूया शृणुध्वमिति ऐं ह्रीं ॐ जय जय श्री मार्कण्डेय पुराणे श्रावणे के ब्रह्मते देवी महात्म्ये प्रथमोत्सवः श्री जगदम्बार्पणम्।